શ્લોક નંબર 91 પુરુષોત્તમ पुरुषोत्तममूर्त्या तत् मध्यखण्डे यथाविधि सहितं सप्तते मूर्ति रक्षरक्षापि ब्रह्मणः। શ્લોક નંબર 92 એવમેવ एवमेव गृहाद्येषु कृतेषु मन्दिरेष्वपि मध्ये प्रस्थाखये नित्यं साक्षरः पुरुषोत्तमः। શ્લોક નંબર 93 પ્રાતઃ સાયં प्रातः सायं यथा कालं सर्वे सत्सङ्गिभिर्जनैः ની निकटं मन्दिरं गम्यं भक्त्या दर्शय प्रत्यहम्। શ્લોક નંબર 94 યથા यथात्मधर्मरक्षा स्यात् तथैव वस्त्रदानम्। સત્સંગી सत्सङ्गी नरनारीभिः करणीयो हि सर्वदा। શ્લોક નંબર 95 સત્સંગ દૃઢતાર્થમ सत्सङ्गृढतार्थं हि सभासम् अन्धिके स्थितं गन्तव्यं पतिसत्ताहं मन्दिरं वाप्य मण्डलम्। શ્લોક નંબર 96 સ્વામિનારાયણ स्वामिनारायणौ साक्षात् अक्षराधिपति हरि। પર परमात्मा परब्रह्म भगवान् पुरुषोत्तम। શ્લોક નંબર 97 સ એક स एक परमोपास्य इष्टदेवो हि नः सदा। તસ્યૈવ तस्यैव परदा भक्ति तस्यैव सर्वदा भक्ति करणीयो हि કર્તવ્ય कर्तव्यो हि सर्वदा કર્તવ્યાનન્ય कर्तव्यानन्य भावतः કર્તવ્યાનન્ય ભાવતઃ ખૂબ સરસ હો 97 શ્લોક કમ્પ્લીટ અને ઉભા રહે